मनसि निधाय संस्थानस्य मान्यनिर्देशकाः बह्व्यः योजनाः चालयन्ति। तासु योजनासु एका योजना इयं कि ऑनलाइन माध्यमेन संस्कृत संभाषण कक्षा, तथैव संस्कृत संभाषणाय एव अपरा कक्षा संस्थान पक्षतः प्रचलति। गृहे गृहे संस्कृतम् इति योजनान्तर्गते ताः कक्षाः ऑफलाइन माध्यमेन विद्यालयेषु आयोज्यन्ते। तत्रापि छात्राः आगत्य संस्कृत भाषां पठन्ति। तथैव संस्कृत ग्रन्थानां वा संस्कृते निहित विद्यानां संरक्षणाय अन्याः योजनाः यथा योग प्रशिक्षणं, तत्र योग विद्यायाः प्रशिक्षणं प्रदीयते। तथैव ज्योतिष पुरोहित्य कर्मकाण्ड एतेषां विषयाणामपि प्रशिक्षणं प्रदीयते। तथैव ये छात्राः यूपीएससी परीक्षां लिखितुम् इच्छन्ति संस्कृत विषयम् अधिकृत्य, तेषां कृते अपि संस्थानेन अवसरः कल्पितः वर्तते। तेषां कृते अपि कक्षा आयोज्यते। तथैव आवर्षं संस्थानं सम्पूर्णेऽस्मिन् उत्तरप्रदेशे बहूनि संस्कृत सम्मेलनानि, बह्व्यः गोष्ठ्यः अथ च संस्कृत कार्यक्रमान् आयोजयति। अनेन प्रकारेण मुख्यं लक्ष्यं मनसि निधाय एव कि अस्माकं संस्कृतभाषायाः प्रचार प्रसारः विकासः अथ च संस्कृतम् अस्माकं समेषामपि जनभाषा वा व्यवहारिकी भाषा भवेत्। एतत् सर्वं मनसि निधाय संस्थानं सदैव कार्यं कुर्वन् अस्ति। तत्र भवन्तः समेपि अस्माकं सहायकाः। यदि भवन्तः सहायकाः न भवेयुः तर्हि एतत् कार्यं कदाचित् असम्भवम् एव भवेत्। अतः भवद्भ्यः सर्वेभ्यः शुभकामनाः प्रयच्छामि। अथ च इयम् आशा मदीया वर्तते यत् कि भवन्तः एवमेव संस्थानेन सह वा स्वातन्त्र्येण वा मिलित्वा संस्कृत मातुः सेवायां सदैव संलग्नाः भवन्तु। सदैव भवतां सर्वेषामपि लक्ष्यं भवेत् कि अस्माकं सर्वेषामपि व्यवहारिकी भाषा संस्कृतं भवतु इति। ओम इति शान्तिः। धन्यवादः महोदयाय। अस्माकम् अतिथिवर्यः अस्माकं समूहे युक्ताः एकवारं महोदयानाम् अस्मिन् सत्रे हार्दं स्वागतम्। परिचय पुरस्सरं महोदयानां वाचिक स्वागतं व्याहर्तुं संस्थानस्य प्रशिक्षक श्री गोपाल मिश्र महोदयम् आकार्य। श्री गोपाल कृष्ण धन्यवादः महोदय। यथा भवन्तः जानन्ति एव यत् एतत् सत्रम् उत्तरप्रदेश संस्कृत संस्थानद्वारा आयोजितं भवति। उत्तरप्रदेश संस्कृत संस्थानस्य बह्व्यः योजनाः सन्ति। यथा अस्माकं प्रशिक्षण समन्वयगणे ये सन्ति तादृशाः धीरज दिव्यरञ्जन महोदयाः उक्तवन्तः योजना विषये। अतः अहम् अधिकं न वच्मि। अद्यतन कार्यक्रमे ये अस्माकम् अतिथयः समागताः वर्तन्ते तेषां परिचयं कारयामि। एते महोदयाः तत्र कुलपतिरूपेण विराजमानाः सन्ति। बिहारस्य विश्वविद्यालयः वर्तते श्री कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालयः। तत्रैव एते महोदयाः कुलपतिरूपेण विराजमानाः सन्ति। तथा च एका अंतर्राष्ट्रीया संस्था वर्तते संस्कृत भारती। प्रायः ये संस्कृतं पठन्ति, अहमपि संस्कृत भारती द्वारा एव संस्कृतं वक्तुं समर्थः अभवम्। तत्र महोदयाः सद्यः एव अखिल भारतीया गोष्ठी संपन्ना हरिद्वारे
तत्र महोदयाः अखिलभारतीयविद्वत्परिषदः संयोजकाः अपि सन्ति। अतः महोदयानाम् अहं स्वागतम् अभिनन्दनं वन्दनं च करोमि। समयः अल्पः आसीत्। अहं महोदयाय निवेदितवान् यत् महोदयाः कृपया अस्माकं भौतिकसत्रे आगच्छन्तु। महोदयाः सहर्षं स्वीकृतिं दत्तवन्तः। अतः महोदयाय पुनः पौनः पुन्येन अहं धन्यवादं करोमि। इयं योजना उत्तरप्रदेशसंस्कृतसंस्थानपक्षतः भवति। अतः अस्य संस्थानस्य निदेशकवर्यं न स्मरामः चेत् तत्तु असम्यक् एव। अस्माकं निदेशकवर्याः सततसंस्कृतकार्ये निरताः भवन्ति। इयं योजना 2018तमवर्षात् पूर्वम् आफ्लैन् अनन्तरम् इदानीम् आन्लैन् आफ्लैन् द्वयमपि चलति। एका द्वितीया अस्ति आफ्लैन्, तत्र गृहे गृहे संस्कृतं योजना। आन्लैन् माध्यमेन अत्र एवमेव प्रातःकाले 8 वादनात् सायङ्काले 9 वादनपर्यन्तम् अत्र कक्षाः चलन्ति। देशविदेशेभ्यः अत्र जनाः पठन्ति। तर्हि निदेशक महोदयाय धन्यवादं करोमि, यतोहि एतेषां सहयोगं विना अत्र कार्यं भवितुं न शक्नोति स्म। अतः महोदयाय अहं भूरिभूरिशः धन्यवादं करोमि। अनन्तरम् अस्माकं ये अन्ये अधिकारिणः सन्ति संस्थानस्य, यथा प्रशिक्षण समन्वयकाः श्रीमन्तः सुधीष्टमिश्रमहोदयाः, येषां नेतृत्वे अत्र प्रशिक्षकाणां प्रशिक्षणं चलति, तेषां निर्देशने, तथैव कार्यालयेषु तत्र ये सन्ति दिनेश महोदयाः, तथा च सम्प्रति भगवान् सिंह महोदयाः वर्तन्ते। एतेषां सहयोगं विना अत्र कार्यं तु सम्भवितुं न शक्नोति, कार्यस्य सम्भावना नासीत्। अतः सर्वेभ्यः अपि अहं धन्यवादं करोमि, स्वागतम् अभिनन्दनं च करोमि। अत्र इतोपि अस्माकं तत्र प्रशिक्षणसमन्वयकगणेषु वर्तन्ते श्रीमन्तः धीरज मैथाडी महोदयाः, दिव्यरञ्जन महोदयाः, सुश्री राधा शर्मा महोदयाः। एतेषां सर्वेषामपि महोदयानाम् अहं हार्दं स्वागतम् अभिनन्दनं वन्दनं च करोमि। इतोपि अत्र ये प्रशिक्षरूपेण समागताः वर्तन्ते, यतोहि भवतां विना अस्य कार्यक्रमस्य औचित्यमेव नासीत्। अतः भवतां समेषामपि अहं हार्दं स्वागतम् अभिनन्दनं वन्दनं करोमि। अस्तु, धन्यवादाः। ये केऽपि आभासीयमाध्यमेन इदानीं योजिताः अथवा अनन्तरं द्रक्ष्यन्ति, सर्वेषामपि हार्दं स्वागतमस्ति। धन्यवादः, नमो नमः। धन्यवादः महोदयाय। इदानीम् एतस्मिन् प्रेरणासत्रे प्रशिक्षुषु प्रस्तुतिकालः। सर्वप्रथमम् अहं क्षितौ राजते भारत स्वर्णभूमिः इति गीतं प्रस्तौतुं सरोज महोदयाम् आह्वयामि। सरोज महोदय। अस्ति वा सरोज महोदय? अन्म्यूट् करोतु महोदय। क्षम्यतां महोदय। नमो नमः सर्वेभ्यः। मम नाम सरोजः। अहं वडोदरानगरे निवसामि। अहं भवतां सर्वेषां समक्षम् एकं गीतं प्रस्तौमि, यस्य शीर्षकः अस्ति क्षितौ राजते भारत स्वर्णभूमि। अर्थात भारत देश इस धरती पर स्वर्णभूमि के समान सुशोभित हो रहा है। सुपूर्णं सदैवास्ति खाद्यानि नदीनां जलमयात् पीयूषतुल्यम् इयं क्षितौ राजते भारत स्वर्णभूमि। क्षितौ राजते भारत स्वर्णभूमि। त्रिशूलाग्निनागरी पृथिव्यस्त्रघोरैर्यडूनां महाशक्तिविपूरितेयं। त्रिशूलाग्निनागरी पृथिव्यस्त्रघोरैर्यडूनां महाशक्तिविपूरितेयं।
इयं मेरे भोग्या तथा कर्म सेव्या जगद्वन्दनीया च भूदेव गेया इयं मेरे भोग्या तथा कर्म सेव्या जगद्वन्दनीया च भूदेव गेया सदा पद्मनामूर्धमानां धरेयं चितौ राजते भारतवर्षभूमि चितौ राजते भारतवर्षभूमि इयं ज्ञानिनां चैवैज्ञानिकानां विपश्चिज्जनानामियं संस्थितानाम् इयं ज्ञानिनां चैवैज्ञानिकानां विपश्चिज्जनानाम् इयं संस्कृतानां बहूनां मतानां जनानां धैर्यं चितौ राजते भारतवर्षभूमि चितौ राजते भारतवर्षभूमि इयं शिल्पिनां यान्त्रिकविद्याधराणां विशकास्त्रीणां प्रबन्धे युतानाम् इयं शिल्पिनां धराणां विशकास्त्रीणां प्रबन्धे युतानां नटानां नटीनां कवीनां धैर्यं चितौ राजते भारतवर्षभूमि चितौ राजते भारतवर्षभूमि वने दिग्गजानां तथा केसरीणां तटीनामियं वर्तते भूधराणां वने दिग्गजानां तथा केसरीणां तटीनामियं वर्तते भूधराणां शिखीनां शुकानां पिकानां धैर्यं चितौ राजते भारतवर्षभूमि चितौ राजते भारतवर्षभूमि चितौ राजते भारतवर्षभूमि धन्यवादः जयतु भारतं जयतु नमस्ते धन्यवादः महोदयायै इदानीम् एतस्मिन्नेव क्रमे लघुनाटिकां प्रस्तोतुं जयन्तपाठक महोदयम् आह्वयामि जयन्तपाठक महोदय नमो नमः सर्वेभ्यो नमो नमः मम नाम जयंत अवधूत पाठक अहं पुणे नगरी वसामि एकं लघु नाटिकां प्रस्तुतं करोमि सर्वसमक्षम् एकः मनोरुग्णः आसीत् तस्य नाम मिलिन्दः एके प्रभाते मिलिन्दः प्रतिवेशिनं निनाद प्रति गत्वा उच्चैः आक्रोश हे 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 निनाद हे हे निनाद निनाद हे निनाद भो निनाद हे आगच्छामि त्वम् एतावत् रोदिषि उच्चैः परिस्ताय मां अरे द्वारेण चारशावकः उदरे प्रविष्टः शृणु गुर्गुरायते वयस्य न मार्गारः वातविकारः भवेत् वैद्यं प्रति गच्छावः न वैद्यं प्रति न गच्छावः शल्यविशारदं प्रति गच्छावः शल्यविशारदम् मूर्खजनचित्तं न समाराधये सत्यं खलु शल्यविशारदम् किं वदति
से अस्तु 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 चिंता मा सत्क्रियां कृत्वा निष्कासयामि चिंता मा अन्य किन्तु शुभ प्रभात मिलिंदः शुभ प्रभात कथमस्ति पश्य एष मार्जार शावकः तव उदरे आसीत् अधुना निश्चिन्तो भव परन्तु डॉक्टर परं मम उदरे तु पृष्ठमार्जारः प्रविशत् एष तु श्वेतः धन्यवाद धन्यवाद महोदय उत्तमम् उत्तमम् अति उत्तमं शोभनम् धन्यवादः महोदयाय अधिकं समयं न स्वीकृत्य साक्षात् अहम् अस्मिन् सत्रे मुख्यवक्तृत्वेन अतिथित्वेन च समागतेभ्यः प्रोफेसर लक्ष्मीनिवास पाण्डेय महोदयेभ्यः अस्मभ्यं पाथेयं प्रदानाय सादरं विनिवेदयामि। श्री एक निमेष। लक्ष्मीनिवास पाण्डेय सर्वेभ्यः नमो नमः। शारदा शारदां भोज वदना वदना मुझे सर्वदा सर्वदा अस्माकं सन्निधिं क्रियात्। या देवी बोधरूपेण मद्बुद्धिमदितस्तुषि सदा मां प्रेरयति वाचा तया तामेव संस्थ। महता प्रमोदस्य विषयः यत् उत्तर प्रदेश संस्कृत संस्थानेन संस्कृत भाषा प्रशिक्षण वर्गः समायोज्यते। तन्मध्ये भवन्तः सर्वेपि प्रशिक्षणं प्राप्नुवन्तः सन्ति। कार्यक्रमेऽस्मिन् मामपि आहूतवन्तः। अस्मिन् सन्दर्भे ये अत्र निदेशकाः विनय श्रीवास्तव महोदयः गतमासे एव तेषां बहु इच्छा अस्ति कथं वा सर्वे आगच्छन्तु संस्कृतज्ञाः मम सकाशे विभिन्न परियोजनाः कर्तुम् अहं सिद्धोऽस्मि इति। पुनश्च जगदानन्द झा प्रभृतयः सर्वेषां कृते मम अभिनन्दनानि। पुनश्च भवन्तः संस्कृतभाषायाः प्रशिक्षणं प्राप्य अस्य अभ्यासोऽपि करणीयः। गृहे तस्य व्यवहारः करणीयः। नो चेत् अभ्यासाभावे सर्वं कदाचित् स्मृतं भवेत्। अभ्यासाभावेनैव संस्कृतभाषायाः समाजे एषा स्थितिरपि जाता। यतोहि बहु कालपूर्वम् अस्माकं देशे सम्पूर्णमपि शिक्षणं संस्कृतभाषामाध्यमेनैव आसीत्। सर्वाणि शास्त्राणि संस्कृतमाध्यमेन पाठ्यन्ते स्म। सर्वे विषयाः संस्कृतमाध्यमेन आसन्। तर्हि अवश्यमेव समाजे संस्कृतस्य व्यवहारः आसीत्। नो चेत् एते सर्वेपि कालिदासादयः किमर्थं ग्रन्थान् रचितवन्तः, कस्य कृते रचितवन्तः? यदि क्लिष्टा अस्ति एषा भाषा, कठिना अस्ति, तर्हि कठिनां भाषां किमर्थं ते सर्वे लिखन्ति? न कोऽपि यदि अवगच्छति, न कोऽपि पठति, न कोऽपि व्यवहारं करोति, तर्हि किमर्थं भवति? तर्हि अवश्यमेव अनेन ज्ञायते यत् तस्मिन् काले जनाः परस्परं वार्तालापं कुर्वन्ति स्म, नाटकानां मञ्चनं कुर्वन्ति स्म, गीतानि श्रुत्वा आस्वादनं कुर्वन्ति स्म। परन्तु कालान्तरे यत् वैदेशिकानाम् आक्रमणेन अस्माकं शिक्षापद्धतिः परिवर्तिता, अस्माकं संस्कृतौ या कुठाराघातः करणीयः इति मेकाले इत्यादि भवद्भिः श्रुतमेव
तेन कारणेन शिक्षायाः स्वरूपमेव परिवर्तितं जातम्। संस्कृतं केवलम् एकं विषयरूपेण पाठ्यते स्म, न तु भाषा एव विस्मृता सर्वदा। संस्कृत इस् ए स्कोरिंग सब्जेक्ट। बहवः वदन्ति, इदानीं बहवः अधिकारिणः सन्ति, मयापि 10वीं कक्षापर्यन्तं पठितम्, 8वीं कक्षापर्यन्तं पठितं, काम्पिटिशन् परीक्षायामपि स्वीकृतं, बहु स्कोरिंग आसीत्, बहवः अङ्काः प्राप्ताः। अरे कथं प्राप्यते अङ्काः? यतोहि अस्माभिः संस्कृतज्ञैः औदार्येण केवलम् एकपृष्ठं पृष्ठद्वयमपि सर्वं लिखति, उत्तरम् 80, 90, 80 ले जाओ दत्तवन्तः। नो चेत् तदेव हिंदी भाषायां वा अन्य भाषायां वा कियत् लेखनीयं भवति छात्रेण? 10वीं कक्षायामपि प्रायः 15 पृष्ठानाम् उत्तरपुस्तिका भवति हिंदी भाषायां वा अन्यत्र वा। तावत् लिखिते चेदपि बहवः अङ्काः न प्राप्यते। यतो अभिव्यक्ति सामान्यं न भवति, परन्तु अत्र केवलम् एकश्लोकं लिखतु 5 अङ्काः स्वीकरोतु, 10 वाक्यानां निबन्धं लिखतु 20 अङ्काः स्वीकरोतु, यथेष्टं। तर्हि एतादृशकारणेन विषयरूपेणापि तस्य सम्यक् पठनं न जातं, भाषारूपेण व्यवहारः गतः। अस्माकं संस्कृतज्ञानामेव दोषः। वयं तावत् अस्य व्यवहारः आवश्यकः इति न चिन्तितवन्तः। केवलं पठामः पाठयामः पर्याप्तं। तर्हि पठामः पाठयामः पर्याप्तं चेत् कुत्र भवति तत्? समाजे न भविष्यति व्यवहारे, गृहे व्यवहारे न भविष्यत्येव। कालान्तरे जनाः सर्वे पठितुं नागच्छन्ति। तर्हि कापि भाषा अस्ति, किमपि मन्त्राः श्रूयन्ते, आनो भद्रा कृत्वा स्वस्ति न इन्द्रो पूजा पाठे चलति भवतु, केचन व्यवहारं कुर्वन्ति, परन्तु किञ्चित् सम्यक् अस्ति, मधुरं श्रूयते। अवगमनं न भवति, कठिनम् अस्ति, परन्तु मधुरम् अस्ति, किमपि दिव्यम् अस्ति, किमपि पवित्रम् अस्ति इति वदन्ति जनाः। अस्तु, देवभाषा, पूजां कुर्मः। देवभाषा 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 इति उक्त्वा जनाः देवानां भाषा देवाः वदन्तु, वयं किमर्थं वदामः? अथवा देवालयपर्यन्तं देवालयभाषा पूजापाठेषु भवति, देवालयभाषा अस्ति। अथवा उत्तरप्रदेश संस्कृतसंस्थाने बृहत् पुस्तकालयः अस्ति, तादृश बहवः पुस्तकालयाः सन्ति। पुस्तकालये सरस्वती स्वरूपा तिष्ठति पुस्तकालयभाषारूपेण। नो चेत् केषाञ्चन अस्माकं पण्डितानां मस्तिष्के आगत्य पण्डितानां भाषा जाता, पुनः केषाञ्चन छात्राणां मस्तिष्के आगता, तर्हि तावत्पर्यन्तमेव पठनपाठनमाध्यमेन जातम्। समाजे व्यवहारः न जायते, तेन कठिनं भवति। कठिनं किमर्थं भवति भो? या कापि भाषा, भवन्तः गृहे वदन्ति हिंदी भाषां, कथं वदन्ति हिंदी भाषा? कस्य कृते कठिना अस्ति? लघु बालः अपि कथं वदति हिंदी भाषा? भवन्तः कदाचित् वदेयुः, अरे तत्तु गृहे वदन्ति, गृहे बाल्यकालात् वदन्ति, मातृभाषा अस्ति, अतः व्यवहारः अस्ति। अस्तु, आङ्ग्लभाषां कथं वदन्ति लघु लघु बालकाः विद्यालयेषु? तत्तु मातृभाषा नास्ति, अस्माकं परिचिता भाषा नास्ति, अस्माकं भारतस्य संस्कृतौ तस्य व्यवहारः नासीत्। सर्वत्र समाजे प्रतिदिनं तथा तु न श्रूयते। तथापि केवलं विद्यालये अध्यापकः आङ्ग्लव्यवहारं करोति, लघु लघु वाक्यानि वदति, दैनिक व्यवहारे के शब्दाः सन्ति तद् वदति। ए फॉर एप्पल, बी फॉर बैट इति प्रारम्भं करोति। हिन्द्यामपि आ से अनार, आ से आम इति व्यवहारं कुर्वन्ति, तथा शिक्षणं भवति। तर्हि अस्माकं समीपे बालाः लघु लघु बालाः चेत् जानन्ति किं व्यवहारः करणीयः, कथं व्यवहारः करणीयः। परन्तु संस्कृते तर्हि यदि आङ्ग्लभाषा अपरिचिता अस्ति तत् कर्तुं शक्यते, तर्हि अवश्यमेव संस्कृतविद्वांसः एतत् कार्यं कर्तुं शक्नुवन्ति एव। परन्तु न कृतम् अस्माभिः, अस्माकं कल्पना एव नासीत् अस्य व्यवहारः अपेक्षितः। किमर्थं व्यवहारः न
चिन्तितम् अस्माभिः। संकोचः कृतः, व्यवहारस्य आवश्यकता न अनुभूता, संकोचः कृतः, तेन अभ्यासः न जातः, अभ्यासाभावे व्यवहाराभावः भाषा कठिना जाता। इदानीम् अनुभूयते अस्माभिः यद् अस्माकं पूर्वजैः अथवा कदाचित् शतवर्षाणां पूर्वं ये आसन्, बहु पुरातनं न वदामि, शतवर्षाणां पूर्वं ये आसन्, तैः एताः कल्पना न कृता, आवश्यकता न अनुभूता। तस्य हानि इदानीं दृश्यते यत् समाजे संस्कृतं कठिनमिति अनुभवः। तर्हि भाषारूपेणस्य व्यवहारार्थं भाषाशिक्षणं भवन्तः जानन्ति, अस्माकं वेदाः श्रुतिपरम्परा एव सर्वे ज्ञातवन्तः। तत्र पठनं लेखनं नासीदेव, केवलं श्रुतिपरम्परा, श्रुत्वा तस्य स्मरणं, स्मरणेन पुनः उच्चारणं, पुनः कण्ठस्थीकरणं। वेदानाम् आवश्यकता तावत्पर्यन्तमेव आसीत्, केवलं श्रवणम्, उच्चारणं, कण्ठस्थीकरणं, श्रवणम्, उच्चारणं, कण्ठस्थीकरणं, पाठः, तावत्। शास्त्राणां न्यायशास्त्रं, मीमांसा, व्याकरणम् इत्यादीनां किञ्चित् तस्य कृते किञ्चित् साक्षात् पठनम् अपेक्षितं संस्कृतमाध्यमेन, यतोहि पङ्क्तिः अस्ति, ग्रन्थानां पठनम् अपेक्षितं। तर्हि ग्रन्थः केवलं पठितः, तावत्पर्यन्तं शास्त्रार्थः कृतः, शास्त्रचर्चा कृता, भाषणं कृतं, कुत्रापि समारोहे भाषणं जातं, सम्मेलने भाषणं जातं, विद्वत् समाजे भाषणं सञ्जातम्, अथवा संस्कृतविद्यालये, महाविद्यालये, विश्वविद्यालये किञ्चित् सेमिनार् जातं, तत्रैव तावत्पर्यन्तमेव जातम्। पर सामान्यरूपेण भाषायाः व्यवहारः कथं भवति? भाषणेन, या भाष्यते सा भाषा। इदानीम् एतादृशपुस्तकेषु यत् दृश्यते, एषा भाषा नास्ति, एषा तु लिपि अत्रैव तिष्ठति। यावत्पर्यन्तं मुखेन वयं न भाषणं कुर्मः, तर्हि भाष्यते भाषा, भाषायाः व्यवहारः मुखेन भवति। तत् शास्त्रपङ्क्तिभिः न कर्तुं शक्यते। तत्र अको सवर्णे दीर्घः एकः वदति, अन्यः इको एणचि वदति, इदं सूत्रमाध्यमेन वार्तालापः न भविष्यति। अथवा एकः धर्मक्षेत्रे कुरुक्षेत्रे इति वदति, अन्यः वासांसि जीर्णानि इति गीताश्लोकं वदति, तथा तु सामान्यव्यवहारः न भवति। अथवा काव्यस्य प्रयोजनं कोऽपि वदति, अन्यः किमपि काव्यलक्षणं वदति, तथा तु व्यवहारः न भवति। तत्सर्वं केवलं तावत्पर्यन्तमेव सीमितं भवति, भाषणपर्यन्तमेव सीमितम्। तर्हि लौकिकव्यवहारे यदपेक्षितं तत्र संस्कृतपाठ्यक्रमे न पाठ्यते। साक्षात् लघुसिद्धान्तकौमुदी वा, अमरकोशः वा, अन्यत् वा, नाटकं वा, तावदेव पाठ्यते। अ से अनार, ए फॉर एपल भवति तत्र। अनेन छात्राणां मनसि, सर्वेषां मनसि जातं, एषा भाषा दैनिकव्यवहारस्य कृते नास्ति एव। अस्माकं पूर्वजाः अतः एव अस्य व्यवहारं न कृतवन्तः, केवलं पठनार्थम् अस्ति। परन्तु या कापि भाषा यदि शिक्षणं भवति, तर्हि श्रवणं, भाषणं, पठनं, लेखनं, चत्वारि सोपानानि। सर्वप्रथमं श्रवणं, तदनन्तरं भाषणम्। एतद् मौखिकपक्षः प्रथमं दृढः भवेत्। संस्कृतस्य मौखिकपक्षः दृढः न भवति, व्यवहारपक्षः दृढः न भवति। साक्षात् पठनं लेखनं, पठनं लेखनं, पठनं लेखनं, तर्हि तद् व्यवहारे नागच्छति। अयं दोषः अस्माकं संस्कृतशिक्षा व्यवस्थायां जातः। तर्हि तस्य दूरीकरणार्थम् एतदपेक्षितं यत् श्रवणं करणीयं। तर्हि श्रवणं कथं भविष्यति? यः जानाति स वदति, तदा एव श्रवणं भविष्यति। अहं संस्कृतं जानामि, परन्तु अन्यः न जानाति, स कथं शृणोति? यदि अहं वदामि स शृणोति। स संस्कारः मया कारणीयः, अस्माभिः कारणीयः, अस्माभिः न कृतं। तर्हि श्रवणं न भवति, तर्हि यः न शृणोति स भाषणं कर्तुं न शक्नोति। अतः अस्माभिः समाजः दृष्ट्या
बधिरः कृतः, समाज को हमने संस्कृत की दृष्टि से बहरा बना दिया, क्योंकि संस्कृत सुनने का हमने उसको अवसर ही नहीं दिया, भाषा सुनने का अवसर ही नहीं दिया। तर्हि यः न शृणोति श्रोतुं शक्नोति सः बधिरः भवति, मूकोऽपि भवति। तर्हि अस्माभिः समाजः संस्कृतदृष्ट्या बधिरीकृतः, मूकीकृतः, हमने बहरा और गूंगा बना दिया संस्कृत के मामले में समाज। तो विद्वान बन जाए, वो सब बन जाए, सब भाषण हो जाए, उससे भाषा का रक्षण नहीं होता, भाषा का व्यवहार है। ये बहरापन और गूंगापन जो हमने बनाया है संस्कृतज्ञों ने, हमारी गलती रही, हमने इसकी कल्पना नहीं की कि इसका क्या हानि हो सकती, क्या दोष हो सकता है, तो वह दूर करना आवश्यक है। तर्हि एतस्य कृते प्रथमं यदि श्रवणं भाषणं भवति तर्हि पठनं लेखनम् अनन्तरं कर्तुं शक्यते। 40 वर्षेभ्यः पूर्वं 1981 में संस्कृत संभाषण शिबिरस्य आन्दोलनं प्रारब्धं तिरुपति नगरे। अहं पठन् आसं, छात्र आसं। मया सह कश्चन छात्रः तत्र चमू कृष्णशास्त्री, सः गत्वा, यतोहि तिरुपति विद्यापीठे एकः व्यवहारः आसीत्, 9 मासे गते पीठे को न भाषेत संस्कृतम। 9 महीने कोई विद्यापीठ में रहेगा तो कैसे संस्कृत नहीं बोल पाएगा, क्योंकि तत्र अन्ये जनाः आसन्, भिन्न भिन्न राज्येषु आसन्, परस्परं तेषां सम्पर्क भाषा संस्कृतमासीत्। अतः तिरुपति विद्यापीठे भाषणं संस्कृतमासीत्, पाठनं संस्कृते आसीत्, परस्परं व्यवहारः संस्कृते आसीत्। परन्तु तस्य मनसि कल्पना आगता, विद्यापीठानन्तरं जनाः पुनः विस्मरन्ति। अतः सः गत्वा बेङ्गलूरुनगरं गत्वा, उडुपीनगरं गत्वा, बहूभिः सह मिलित्वा एकां योजनां कृतवान्। 10 दिन सम्भाषण शिबिरं, 20 घण्टाः प्रतिदिनं, घण्टाद्वयं 20 घण्टाः। तर्हि तन्माध्यमेन प्रतिदिनम् अस्माभिः किं करणीयम्। अतः अस्माकं मनसि यद् नूतनं जातं, संस्कृतं केवलं पूजाकार्येषु अस्ति, अनन्तरं सामान्यव्यवहारः कुत्र भवति। वयं चलच्चित्रस्य विषये इदानीं बहवः सन्ति, अत्र छात्राः सन्ति, परस्परं किं वार्तालापं कुर्वन्ति, चलच्चित्रस्य विषयं कुर्वन्ति। अरे अमिताभ बच्चन समीचीन नेता अभिनेता अस्ति, माधुरी दीक्षित सम्यक् नर्तनं करोति, तदेव किल। अथवा राजनीतिविषये केचन वार्तालापं कुर्वन्ति, क्रीडाविषये सचिन तेंडुलकर कथं क्रीडति इत्यादि वार्तालापं कुर्वन्ति प्रतिदिनं व्यवहारे। परन्तु एतत् संस्कृते कथं करणीयं न चिन्तयन्। संस्कृते एतेषां सचिन तेंडुलकर वाक्यम्, अमिताभ वाक्यं यदि कुर्मः तर्हि पापः भवति वा। केवलं देवस्मरणार्थमेव संस्कृतभाषा अस्ति वा। भाषा तो भाषा। अस्यां भाषायां राजनीतिचर्चा, क्रीडाचर्चा, चलच्चित्रचर्चा, सामान्य अस्माकं ये मित्राणि सन्ति तैः सह आलापः, गृह या चर्चा सर्वं कर्तुं शक्यते। परन्तु तदर्थम् एतस्य उपयोगिता अस्माभिः न स्वीकृता। तर्हि एतत् कार्यं संस्कृतभारत्या साधितं। यत् 400-500 शब्द भवन्ति, ये प्रतिदिनम् अस्माभिः व्यवहारः क्रियते। प्रातः आरभ्य, प्रातः उठामि, अहं पिबामि, दुग्धं पिबामि, चायं पिबामि, भोजनं करोमि, अत्र गच्छामि, तत्र गच्छामि, इत्यादि वाक्यानि भवन्ति। एतत् लघुकौमुदी मध्ये नागच्छति, अमरकोश पठनेन न भवति, तदा काव्यप्रयोजनं रसगङ्गाधरेण ध्वजालोकेन न भवति। तदेव पाठयित्वा संस्कृत अध्यापकाः मोक्षम् इति चिन्तयन्ति। परन्तु एतद् न कृतम्। अतः संस्कृतभारत्या एतत् कार्यं कृत्वा विगत 40 लगभग 40 वर्षों से अस्माभिः एतत् कार्यं समाजे क्रियते। तर्हि प्रथमवारं यदा अहं लखनऊ-नगरे आगतवान्, तत्र राष्ट्रीय संस्कृत संस्थान, इदानीं केन्द्रीय संस्कृत विश्वविद्यालयस्य लखनऊ परिसरः तत्र गोमती नगरे अस्ति। प्रथमं तत्र अलीगञ्जे आसीत् भाटगृहे। तदानीं नूतनतया 1987 में जब मैं आया, तस्मिन् अस्माभिः कार्यं प्रारब्धमासीत्, एतत् कार्यं संभाषण शिबिरम्। मैं स्वयं 1983 से इसमें लगा हूँ, आज लगभग 40 साल से इस तरह के शिविर चलाते रहा हूँ। तदानीं लखनऊ नगरे अस्माभिः प्रारम्भः कृतः। उत्तर प्रदेश संस्कृत संस्थानस्य बहु सीमित कार्याणि आसन् तदा। प्रतिवर्षम् एकवारं पुरस्कार वितरणं, तदेव प्रमुखं कार्यमासीत्। ततः परं मध्ये मध्ये कदाचित्
चत्वारि पञ्च कार्यक्रमाः तेषां च व्याख्यानानि वा संस्कृतदिवस आचरणं केचन वृद्धाः ज्येष्ठाः सेवानिवृत्ताः ते आगच्छन्ति स्म कार्यक्रमे तत् इदानीं तु भव्यं निर्माणं भवनस्य निर्माणं जातमस्ति संस्कृतसंस्थानस्य तदानीं लघुभवनमासीत् तर्हि अस्माकं राष्ट्रीयसंस्कृतसंस्थानस्य वयं जनाः लखनौ विश्वविद्यालयस्य केचन संस्कृत अध्यापकाः अन्ये सेवानिवृत्ताः एतावदेव 50-60 जनाः आगच्छन्ति स्म कार्यक्रमः भवति परन्तु समाजे अस्माभिः संस्कृतभाषायाः शिक्षणकार्यं समाजे कृतं महता सन्तोषस्य विषयः यत् उत्तरप्रदेश संस्कृतसंस्थानेन एतदपि कार्यं प्रारब्धं यत् प्रशिक्षणकार्यं इतोपि बहूनि कार्याणि कुर्वन्ति पौरोहित्य प्रशिक्षणं वा अन्यानि कार्यशालाः इदानीं यत् सामाजिकजीवनस्य कृते उपयोगिनः सन्ति तदर्थम् अहं संस्थानस्य ये अधिकारिणः सन्ति तेषां भूरिशः अभिनन्दनं करोमि तर्हि एतादृश सामाजिककार्याणि अपेक्षितानि येषां माध्यमेन समाजे संस्कृतभाषायाः व्यवहारः निरन्तरं भवेत् अत्र बहवः सन्ति यत्र भवतां सर्वेषां कृते एता एव मम निवेदनमस्ति एतत् प्रतिदिनव्यवहारे आनयन्तु 1 घण्टा वा अर्धघण्टा वा किमपि वा तत्र संस्कृतस्य वार्तालापः भवतु गृहे एकैकः जनः स्वस्य स्वस्य गृहे गत्वा अन्य गृहे जनाः सन्ति तेषां गृहे अन्ये जनाः सन्ति तान् अपि प्रेरयन्तु वयं प्रतिदिनं किमपि व्यवहारः यथा हिन्दीभाषायां व्यवहारः गृहे चलति आङ्ग्लभाषायाः व्यवहारः परस्परं वार्तालापेन चलति तद्वत् संस्कृतमपि कर्तुं शक्यते इति भवन्तः इदानीं जानन्ति इदानीं सर्वे ज्ञातवन्तः अहं मन्ये यत् संस्कृतम् अहं वदामि तत् कठिनं न स्यात् भवन्तः सर्वे अवगच्छन्ति इति मन्ये किमपि प्रतिस्पन्दः स्यात् केनापि के एवं वदामि तत् अवगमनं भवति अथवा कठिनमस्ति वा परन्तु एतदेव यदि नैयायिकाः वदन्ति शास्त्रमाध्यमेन वदामः तर्हि पङ्क्तिमाध्यमेन तर्हि कदाचित् क्लेशाय भवति परन्तु सर्वत्र सर्वेषाम् आवश्यकता नास्ति यत्र महोदय पूर्णतः अवगमनं भवति अस्तु तदेव मम अस्तु तदेव अस्माकमपि चैलेंज अस्ति अस्माकमपि 10 दिनेषु एतदेव चैलेंज भवति स्म यः कोऽपि भवतु यस्य मुखे एकमपि वाक्यं नास्ति संस्कृतस्य 10 दिनेषु तस्य मुखतः वयं संस्कृतभाषाम् आनयामः केवलं सः मुखस्य उद्घाटनं कुर्यात् मुखस्य उद्घाटनं तु अहं न कर्तुं शक्नोमि मुखस्य उद्घाटनं भवतां मुखस्य उद्घाटनम् अहं न कर्तुं शक्नोमि मम मुख उद्घाटनेन मम अभ्यासः भवति मैं कुछ खाना खाऊंगा मेरे पेट में जाएगा आपके पेट में नहीं जाएगा तो आपको अपने पेट में डालना होगा उसी तरह से आपको मुंह खोलना पड़ेगा तब आपका अभ्यास होगा खाली इतना हमारा चैलेंज होता रहा है हमेशा कि जो भी आए एक शब्द भी संस्कृत का न जानता हो 10 दिन में वो संस्कृत उससे बोलने का आत्मविश्वास सिर्फ हम करा सकते हैं केवल शर्त है कि वो अपना मुंह खोले निसंकोच हो गलतियां होती होने दीजिए पुराने लोगों ने बहुत इसको किया हमारे पंडितों ने एक गलती कर एक शब्द सम्यक प्रयुक्त सुष्ठु प्रयुक्त स्वर्गीय लोके कामधुक भवति इत्यादि बोलकर एक शब्द भी हो सही प्रयोग होगा तभी स्वर्ग लोक जाएगा करके ये कहकर लोगों ने कर दिया कि इसलिए गलती न हो तो उसका सरल उपाय लोगों ने ढूंढ लिया हम बोलेंगे नहीं तो गलतियां होगी ही नहीं तो लेकिन ये कोई तरीके इससे हमने जो है भाषा को जो नुकसान पहुंचा दिया इसका व्यवहार को नुकसान पहुंचा और बंधुआ संस्कृत भाषा दीना नाश बहूनां वर्षाणाम् आक्रमणं जातम् तथापि एषा भाषा इदानीमपि जीवति सा सञ्जीवनी अस्ति अस्मानपि जीवयति अस्याः बहवः व्यवहाराभावात् अस्माकं विरोधिनः एषा मृतभाषा डेड लैंग्वेज इत्यादिकम् उक्तवन्तः तत् एषा सञ्जीवनी अस्ति अतः सा चिन्ता न करणीया एतावत् आक्रमणं सोढ्वापि अस्माकं मुखे इदानीमपि अस्ति बहवः देशास्तु एतावत् काले लुप्ताः बहुत से देशों के भूगोल मिट गए बहव्यः संस्कृतयः लुप्ताः बहव्यः भाषाः लुप्ताः तत् संस्कृतम् एषा अमर भाषा अस्ति सा जीवति केवलम् अस्माकं कार्यमस्ति वयं विना सङ्कोचं दोषाः भवन्तु नाम वारं वारं वदामः दोषाः स्वयमेव दूरीभविष्यति दोषाणां चिन्ता न करणीया इदानीं हिंदी भाषा वदामः क्या हिंदी सब लोग शुद्ध बोलते हैं बंगाल के लोग हिंदी बोलते हैं मराठी के लोग हिंदी बोलते हैं तेलुगु के लोग हिंदी बोलते हैं दक्षिण भारतीय तो उनके में जो है पुल्लिंग स्त्रीलिंग एक वचन द्विवचन कई गलतियां होती हैं
तो क्या उनको कोई कहता नहीं तुम बोलो नहीं, हिंदी मत बोलो, कहते हैं हम? नहीं कहते। समझ हो जाता है, अभिव्यक्ति हो जाती है। हाँ, लिखते समय पढ़ते समय जरूर उनसे संशोधन कर लिया जाता है, ये होता है। लेकिन जिसकी भाषा नहीं है, मातृभाषा नहीं है, अगर बोलेगा तो कुछ कुछ गलतियां होंगी। तो जब मातृभाषा हमारी संस्कृत हमने नहीं बनाई, उसका व्यवहार नहीं किया, तो व्यवहार करेंगे तो गलतियां होंगी। उससे डर कर व्यवहार को नहीं रोकना चाहिए। बिना संकोचम व्यवहार करणीय, दोषा भवन्ति भवन्तु नाम इत्येव मम तत्र सर्वेषां कृते निवेदनम्। एषा एव मम अभ्यर्चना। एतावत् कार्यम् अस्माभिः संस्कृतभारत्याः क्रियते, तदेव कार्यम् इदानीम् अन्याः संस्था अपि, एतादृश संस्था अपि यदि स्वीकुर्वन्ति तर्हि तस्य महतः उपकारः भविष्यति। यत् सर्वे जनाः सरलभाषया व्यवहारम्, इदानीमपि जनाः आनन्दम् अनुभवन्ति। यदा वयं कदाचित् रेल्याने गच्छामः, दूरवाण्या वदामः केनचित् संस्कृतेन, पार्श्वे कोऽपि पृच्छति, अरे भो इदानीं भवन्तः कस्यां भाषायां उक्तं संस्कृतम्? अरे इदानीमपि संस्कृतं वदन्ति जनाः। आश्चर्यं भवति, आनन्दोऽपि भवति। तर्हि तादृश सौभाग्यं वयं किमर्थं न कल्पयामः? बहुत से लोग हैं जो सुनकर बहुत आनंदित और आश्चर्य करते हैं, उनको हम अवसर क्यों नहीं दे रहे हैं इसे आनंदित होने का? तो हम अभ्यास करेंगे और उनके भी जबरदस्ती बोलेंगे। जो लोग हैं, रेल में जाइए, ऑटो में जाइए, कहीं जा रहे, आपस में फोन में बोलिए, तो थोड़ा बहुत भी बोलिए। हर कोई पंडित नहीं है वहां जाने वाला, वो लेकिन भाषा समझ लेगा कि कुछ बोल रहा है तो इतना आनंदित होता है। इदानीं जयंत महोदय के लघुनाटिकां कियत् अभिनयेन कृतवन्तः। अभिनयेन सरलवाक्येन कथं ज्ञातुं शक्यते? गीतमासीत् इदानीं मधुरं गीतं, तत् किमस्य? तर्हि बहवः तादृशाः विषयाः अस्ति। केवलं अत्र पूजापाठः नास्ति इति भ्रमः दूरीकरणीयः। समाजे अयं भ्रमः दूरीकरणीयः। अभिनयस्य कृते भाषा, गीतस्य कृते भाषा, सङ्गीतस्य, क्रीडायाः कृते भाषा अस्ति, महिलानां कृते अस्ति, वृद्धानां कृते अस्ति, सर्वेषां कृते अस्ति, अत्र सर्वम् अस्ति। भाषायां कुर्मः तथैव संस्कृतेपि वयं कर्तुं शक्नुमः, करणीयम्। सर्वे कर्तुं शक्नुवन्ति परन्तु न कुर्वन्ति। ये जो संस्कृत के विद्वान है, पंडित, क्या उनका सामर्थ्य नहीं है? बहुत जो शास्त्रीय आचार्य करते हैं या बीए एमए तक संस्कृत पढ़ते हैं, क्या उनके अंदर सामर्थ्य नहीं है बोलने का? है ना? जब प्राइमरी क्लास का बच्चा इंग्लिश में बोल सकता है तो उससे ज्यादा सामर्थ्य कहाँ चाहिए भाषा बोलने की? खाली कल्पना हमने नहीं की, आवश्यकता नहीं महसूस की कि इस भाषा को बोलना भी चाहिए, इसमें व्यवहार भी होना चाहिए, दैनिक व्यवहार। इसकी कल्पना हमारे लोगों ने, हम संस्कृत विद्वानों ने नहीं की है, जो गलती हमने पहले की है। नहीं तो संपूर्ण संस्कृत विश्वविद्यालय 100 साल से चल रहा है, हमारा संस्कृत विश्वविद्यालय दरभंगा में 60 साल से चल रहा है। तो यहाँ जितने लोग पढ़े हैं, इनके घरों में अगर बोला जाता तो आसपास कितना सुगंधित माहौल बनता, लेकिन हमने ये गलती की है। तो जब भी जागे तब कम से कम हमें करना चाहिए। तो आप लोगों के सौभाग्य के लिए बहुत कृते इदानीं नूतन शिक्षा नीति, राष्ट्रीय शिक्षा नीति यदागता, तत्र भारतीय ज्ञान परंपरा इति उल्लेखः कृतः अस्ति। संस्कृत भाषायाः विषये डायरेक्ट् न उक्तं, परन्तु भारतीय ज्ञान परंपरा माध्यमेन इदानीं सामान्य विद्यालयेषु, सामान्य विश्वविद्यालयेषु अपि भारतीय ज्ञान परंपरायाः सर्वे विषयाः तत्र ज्ञातुं शक्यन्ते। भारतीय ज्ञान परंपरा नहीं जानने से क्या होता है? संस्कृत का मेरे पास भी कोई दौड़ा आ जाता है कि गुरुजी मेरा हाथ देखिए, क्योंकि हर एक को मालूम है कि मैं अगर संस्कृत का हूँ, अध्यापक हूँ, तो मैं हाथ देखना भी जानता होगा, मैं पूजा पाठ कराना भी जानता होगा, कर्मकांड भी करा सकता हूँ, सब जान। लेकिन उनको मालूम नहीं कि कर्मकांड कराने के लिए भाई ये अलग लोग हैं, स्पेशलिस्ट, उनके पास जाना पड़ेगा। हाथ दिखाने के लिए ज्योतिष वाले के पास जाना पड़ेगा। भाषा के विषय में कुछ जाना है तो मेरे व्याकरण का, मैं व्याकरण मेरे पास आ सकते हैं। अभिनय के बारे में जाना हो तो जयंत आदि साहित्य के लोग हैं, ऐसे नाटक लोग हैं, उनके पास जाना पड़ेगा। वो सबको सोचते सब एक ही है, सब। तो भारतीय ज्ञान परंपरा में जो हमारे 18 प्रकार की विद्याएं थी, उसका परिचय जब होगा तब उनको मालूम होगा। और उसकी विद्याओं से जो है विज्ञान के जो विषय है जोड़कर मल्टी डिसिप्लिनरी स्टडीज के लिए जो मौका दिया जा रहा है, उससे क्या कि विज्ञान के, अभी क्या रहा, विज्ञान के छात्र संस्कृत नहीं पढ़ते, संस्कृत छात्र विज्ञान नहीं पढ़ते, तो पुरानी बातें हमारे वैज्ञानिक पांडुलिपियों में वही सड़ रही हैं, पुस्तकालयों में। तो ये परस्पर हो से इस शिक्षा नीति के माध्यम से भारतीय ज्ञान परंपरा सबको परिचित कराया जाएगा और संस्कृत विश्वविद्यालयों में भी आधुनिक विषय आएंगे, तो जिससे परस्पर ये दूरी कम होगी। एक पहली बात होगी।
और दूसरा इसमें भारतीय भाषाओं के माध्यम से उच्च कक्षा में भी पढ़ाने का विधान किया जा रहा है। तो भारतीय भाषाओं को अगर हम जितना भी प्रश्रय देंगे, हम संस्कृत के निकट उतने ही होते जाएंगे। आज जितनी भी भारतीय भाषाएं हैं उन सब में संस्कृत के शब्द पर्याप्त है, कुछ प्रत्यय इधर उधर बदलते। मैं महाराष्ट्र में था एक साल, वहां देखता था हर जगह रसवंती गृह लिखा है, जूस कॉर्नर के रसवंती गृह, केश कर्तनालय हेयर कटिंग सैलून, कितना शुद्ध शब्द। रुग्ण वाहिका, एम्बुलेंस के लिए रुग्ण वाहिका शब्द वही महाराष्ट्र में प्रयोग हो रहा है, रुग्णालय, कितना तो मराठी शब्द है और संस्कृत है। इस तरह से दक्षिण में जाइए, कहीं भी जाइए, केवल एक तमिल में जो है, क्योंकि उनके पास पूरे अक्षर नहीं, वो अंग्रेजी जैसा उनके में थोड़ी कमी है कि उनके पास जितने जो है, जैसे इनके पास 26 अक्षर की दरिद्रता है, वैसे तमिल में भी कुछ कमी है कुछ। बाकी सभी भाषाओं में इसी तरह से हमारे स्पर्श, वो तो हमारे ह्रस्व दीर्घ स्वर है, व्यंजन है, ये सारे बराबर है, एक दो वर्ण छोड़कर। तर्हि यदि संस्कृतेन भारतीय भाषायाः यदि तत्र अभ्यासः भवति तर्हि संस्कृतस्यापि समीपता भविष्यति। अनेन कारणेन भविष्यत्काले अवश्यं तत्र संस्कृतस्यापि सम्यक् व्यवहारः भवितुमर्हति। भवतां सर्वेषाम् अस्मिन् स्वागतमस्ति। अस्मिन् महायज्ञे भवन्तः समाजे आगच्छामः, परस्परं यदि मिलामः अवश्यं संस्कृतेन वार्तालापं कुर्मः। लघु लघु वाक्यानि भवन्तु, किञ्चित् भवतु, परन्तु भवन्तः सङ्कल्पं कुर्वन्तु, इतः परं प्रतिदिनं स्वगृहे स्वसमीपे अवश्यं संस्कृतस्य वातावरणं निर्माणार्थं व्यवहारकरणार्थं भवन्तः अवश्यं प्रयासं करिष्यन्ति। यदि एतत् करिष्यन्ति तर्हि मम एतस्मिन् कार्यक्रमे आगमनस्य भवतः सह वार्तालापस्य किमपि प्रयोजनं नास्ति चेत् यथा पूर्वं चलति तथैव यदि प्रक्रिया चलति तर्हि एतावत्पर्यन्तम् अस्माभिः दोषाः कृताः, स दोषः अग्रे न भवेत् इत्युक्त्वा विरमामि। सर्वेभ्यः धन्यवादाः। जयतु संस्कृतं, जयतु भारतम्। कोटिशः धन्यवादाः महोदयेभ्यः। मुखोद्घाटन संस्कृत व्यवहार इति पाथेयं प्रदाय अस्माकम् उपरि अनुग्रहणं कृतवन्तः महोदयाः। इदानीं अस्मिन् सत्रे समागतानाम् अतिथिनां कार्तज्ञं व्याहर्तुं संस्थानस्य प्रशिक्षक श्री अंशु गुप्त महोदयम् आह्वयामि। श्री अंशु गुप्त। नमो नमः। ध्वनि आयाति वा? आम्। सर्वेभ्यो नमो नमः। उत्तर प्रदेश संस्कृत संस्थानेन ऑनलाइन प्रशिक्षण पाठ्यक्रम निर्माण योजनायाः अंगत्वेन संचालितानां प्रथम द्वितीय स्तर संस्कृत भाषा शिक्षण कक्षाणां माध्यमेन इदं प्रेरणासत्रं समाचर्यते। तस्य अंतर्गते आयोजिते कार्यक्रमे अस्मिन् भवतां सर्वेषामपि हार्दं स्वागतम् अभिनन्दनं च। अस्माकम् अद्य महत् सौभाग्यं वर्तते यत् अस्मन् मध्ये संस्कृतस्य परम विद्वांसः समागताः सन्ति। अहं वक्तारूपेण समागतेभ्यः कामेश्वर सिंह दरभंगा विश्वविद्यालयस्य कुलपतिवर्येभ्यः एवञ्च संस्कृत भारत्याः अखिल भारतीय विद्वत् परिषद संयोजक वर्येभ्यः प्रोफेसर लक्ष्मीनिवास पांडे महोदयेभ्यः हार्दं धन्यवादं विज्ञापयामि। तत्रस्य प्रेरणादायकेभ्यः अस्मत् संरक्षकेभ्यः मान्य निदेशकेभ्यः विनय श्रीवास्तव महोदयेभ्यः अपि हार्दं धन्यवादं विज्ञापयामि। संस्थानेन संचालितायाः समग्र संभाषण योजनायाः यः पर्यवेक्षणं करोति तस्मै योजना सर्वेक्षकाय श्री भगवान महोदयाय अपि हार्दं धन्यवादं विज्ञापयामि। समग्रे प्रशिक्षणे येषां नेतृत्वे समग्रं प्रशिक्षणं येषां नेतृत्वे सम्पाद्यते तादृश प्रशिक्षण प्रमुखेभ्यः सुधिष्ठ कुमार मिश्र वर्येभ्यः अपि अहं हार्दं धन्यवादं ज्ञापयामि। तथा च योजना समन्वयने कक्षा प्रबंधने निरंतरं प्रशिक्षक प्रबंधने च निरंतरं निरतेभ्यः तादृश प्रशिक्षण समन्वयकेभ्यः श्री धीरज मैठाणी वर्येभ्यः अपि श्री दिव्यरंजन महाभागेभ्यः अपि
सुश्री राधा शर्मा भगिनी इत्यस्यै अपि अहं हार्दं धन्यवादं विज्ञापयामि। तत्र संचालने मया सह कृतवद्भ्यां श्वेता वनमाल भगिनी, गोपाल चंद्र मिश्र भ्राता एताभ्यामपि हार्दं धन्यवादं विज्ञापयामि। कार्यक्रमे मंगलाचरणं, गीतिका, प्रतिभा प्रदर्शनं, तथा अनुभव कथनं, कथा इत्येतेषु ये भागं ग्रहणं कृतवन्तः तेभ्यः शिक्षार्थिभ्यः अन्येभ्यः अत्र मम सहयोगी मम प्रतीक्षकगणस्य तत्र प्रतीक्षकाः ये जनाः अपि उपस्थिताः सन्ति तादृशेभ्यः उपस्थितेभ्यः योजनायाः अस्याः प्राणभूतेभ्यः शिक्षार्थिभ्यः अन्य सामाजिकेभ्यश्च हार्दं धन्यवादं विज्ञापयामि। पुनः पुनः पुण्येन पुनरेकवारं सर्वेभ्यः सादरं धन्यवादः नमामि। नमो नमः। धन्यवाद ज्ञापितवद्भ्यः महोदयभ्यः अपि हार्दाः धन्यवादाः। एका उक्तिः स्मर्यते इदानीं मया। समयश्च समतामेति विशिष्टैश्च विशिष्टताम्। विशिष्ट अतिथि महोदयस्य सान्निध्ये इदं सत्रं विशिष्टम् अभवत्। वयम् अपि वैशिष्टतां प्राप्तवन्तः इति अहम् अनुभूये। इदानीं साम्प्रतम् अस्माकम् एतत् सत्रं समाप्तिं प्रति गच्छति। कार्यक्रमस्य अन्तिमचरणे अहं ध्येयवाक्यम् उक्त्वा शान्तिमन्त्रं व्याहर्तुं प्रतीक्षु भावना महोदयाम् आह्वयामि। भावना महोदय। आम नमो नमः महोदय। मम नाम भावना पाण्डेयः। नगरे ग्रामे ग्रामे विलसतु संस्कृतवाणी। सदने सदने जन जन वदने जयतु चिरं कल्याणी। सत्यशील शान्ति समीरा ज्ञान जलागति सारा। कल कल छल छल प्रवहतु दिशि दिशि पावन संस्कृतधारा। ओम सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति। नमो नमः। हाँ श्वेता महोदय, हाँ कृपया एक बार अहं निवेदयामि यत् भवन्तः सर्वे वीडियो उद्घाटयन्तु येन एकं चित्रं सामूहिकं भवेत्। भवती कर्षयतु कृपया। अन्ये सर्वे कृपया स्वस्य वीडियो उद्घाटयन्तु ये ऑनलाइन मध्ये इदानीं सन्ति, येन भवतामपि वार्तायाम् आगमिष्यति चित्राणि। अस्तु। अभवत्। आम्। अस्तु सर्वेभ्यः नमो अस्तु। नमः। एतादृशं सत्रम् अस्माभिः प्राप्येत। एतया कामनया वयम् एतत् सत्रं विसर्जयामः। नमो नमः सर्वेभ्यः। पुनर्मिलामः। यथा अस्माकं कक्षा प्रचलति तथैव श्वः आरभ्य प्रचलिष्यति। भवन्तः स्वकीयां कक्षां गत्वा तत्रैव कक्षां कुर्वन्तु। नमो नमः सर्वेभ्यः। नमस्ते। नमो नमः। प्रणमामि महोदयेभ्यः नमः। नमो नमः सर्वे। नमो नमः। नमस्ते महोदय। नमस्ते। प्रणमामि महोदयाः।